नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म अद्य वयं चम्पूरामायणस्य चतुर्थभागस्य प्रश्नोत्तरस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। सारंगी कः भगवान् श्रीकृष्णः, घनश्यामः कः भगवान् विष्णुः, नारायणं सर्वदेवा कुत्र अपश्यन् क्षीरसागरे, चापः कः धनुः, चातकानां शरण्याः कः नारायणः, शरण्यः कः भगवान् विष्णुः, कालमेघः कः श्रीकृष्णः, त्रिदशाः के देवाः, योगनिद्रायां कः निमग्नाः आसीत् श्रीकृष्णः। भगवतः नारायणस्य योगनिद्रा विषये कस्मिन् ग्रन्थे उल्लेखः वर्तते? देवी भागवत पुराणे तथा दुर्गा सप्तशत्यां च यथा योगनिद्रा यदा विष्णु जगत्येकारणवे कृते आसीत्र्य शेषमभजत कल्पान्ते भगवान् प्रभुः। भगवन् नारायणस्य कान्तिः क्षीरसागरे कस्य शोभा सदृशी अशोभत? पद्मपुष्पस्य जठर शब्दस्यार्थः कः? उदरं। भुजगशयनः कः? विष्णुः। जगद्रक्षणे जागरूकः कः भवति? भगवान् नारायणः। नरसिंहरूपं कः अधरत्? भगवान् विष्णुः। भगवान् विष्णुः कस्य भक्तस्य रक्षां नरसिंहरूपं धृत्वा अकरोत्? भक्त प्रह्लादस्य। हिरण्यकशिपोः वक्षस्थलं कः व्यदारयत्? भगवान् विष्णुः। मिश्रित पुरुष वपुः कः? नरसिंहरूपधारी विष्णुः। विश्वदृष्टिः कः? भगवान् नारायणः। सिंहवेगेन कः अधावत्? नरसिंहरूपधारी भगवान् विष्णुः। नृसिंहः कः? नरसिंहरूपधारी भगवान् विष्णुः। भक्तरक्षकः कः? श्रीकृष्णः। स्तंभविदारकः कः? विष्णुः। सिंहवेगः कः? भगवान् विष्णुः। क्षोमगैरः कः? भगवान् विष्णुः। निद्रामुद्रः कः? भगवान् विष्णुः। द्वैतभागः कः? श्रीकृष्णः। सर्वप्राणी पथप्रदर्शकः कः? भगवान् विष्णुः। पद्मलोचनः कः? भगवान् विष्णुः। सर्वदेवपूज्यः कः? नारायणः तथा विनायकश्च। ऐश्वर्याधिष्ठाता कः? श्रीकृष्णः। स्थावर जंगमानां दुःखापहारकः कः? भगवान् नारायणः। विश्वव्यापकः कः? भगवान् विष्णुः। नारायणः कस्य नाभिप्रदेशात् उत्पन्नाः ब्रह्मणाः? नलिनायतलोचनः कः? नारायणः। महाबलीः कः? भगवान् श्रीकृष्णः। अब्ज जन्मदेशाः कः? विष्णुः तथा जलं च। परमपुरुषः कः? श्रीकृष्णः। क्षीरसागरे स्थितस्य नारायणस्य स्तुतिं के अकुर्वन् देवाः? लंकापतिः कः? रावणः। कस्य आतंकेन सर्वे देवाः आतंकिताः आसन्? रावणस्य। आतंकितदेवाः कस्य निकटम् अगच्छन्? नारायणस्य निकटम्। अमराः के देवाः? अनेक धन संपत्ति परिपूर्णा का लंका नगरी? शतयोजन विस्तृता का लंका नगरी? स्वर्णेन संपन्ना का लंका नगरी? सप्त समुद्रेण परिवृत्ता का लंका नगरी? रक्षोधिपतिः कः? रावणः। रावणस्य राजधान्याः नाम किं? लंकापुरी। लंका नगरीयाः
चतस्रुषु दिक्षु के परिव्याप्तः आसन् सप्त समुद्राः लङ्कानगर्याः भवनेषु कः आच्छादिताः आसीत् सुवर्णाः राक्षसराजः कः रावणाः लङ्कानगर्याः अधिपतिः कः राक्षसराज रावणाः लङ्कानगर्याः ये प्रासादाः आसन् ते कीदृशाः आसन् आकाशचुम्बिनाः लङ्कायां सुवर्णाः कुत्र खचिताः आसन् प्रासादेषु मरीचिः कः किरणाः मरीचिमाल्यः कः सूर्याः मरीचिमाल्यस्य किरणाः कथम् अशोभन्त दीपसदृशाः त्रैलोक्यप्रकाशः कः सूर्याः विबुधाः के देवाः रजनीचराः के राक्षसाः रजनीचरराजाः कः रावणाः दीनदीपः कः सूर्याः बलम् इत्युक्ते किं सैनिकाः अवनी शब्दस्यार्थः कः पृथिवी लङ्कानगरीं कः अवति रावणाः अद्य एतावत्पर्यन्तं चतुर्थभागस्य विषये वयम् आलोचनां कृतवन्तः श्वः पञ्चमभागस्य विषये आलोचनां करिष्यामः अतः सर्वेभ्यः धन्यवादाः नमो नमः।